ॐ नुमेकाग्रमासीनमभिगम्य मकर्षयः प्रतिपूज्य यतान्यायमिदं वचनमब्रुवन् भगवन् सर्ववर्णानां यथा वदनुपूर्वशः अन्तरप्रभावानां च धर्मान्नो वक्तुमर्हसि त्वमेको ह्यस्य सर्वस्य विधानस्य स्वयंभुवः अचिन्त्यस्याप्रमेयस्य कार्यतत्त्वार्थवित्प्रभो स तैः पृष्टस्तदा सम्यगमितो जामहात्मभिः प्रत्युवाचार्यतान् सर्वान् महर्षीं श्रूयतामिति आसीदिदं तमोभूतमप्रज्ञातमलक्षणम् अप्रतर्क्यमविज्ञेयं प्रसुप्तमिव सर्वतः तदस्वयंभूर्भगवानव्यक्तो व्यज्ञयन्निदं महाभूतादिवृत्तो जागाभ्रातुरासीत्तमोऽनुदः यो असावधीन्द्रियग्राह्यः सूक्ष्मो व्यक्तः सनातनः सर्वभूतमयो चिन्त्यः स एव स्वयमुद्बभौ सोऽविद्याय शरीरात् स्वात् सिसृक्षुर्विविधा प्रजाः अपयेव ससर्जादौ तासु वीर्यमवासृजत् तदण्डमभवद्दैमम् सहस्रांशु समप्रभम् तस्मिन्यज्ञे स्वयं ब्रह्मा सर्वलोकपितामहः आपो नारा इति प्रोक्ता आपो वै नरसूनवः ता यदस्यायनं पूर्वं तेन नारायण स्मृतः यत्तद् कारणमव्यक्तं नित्यं सदसदात्मकम् तद् विसृष्टः स पुरुषो लोके ब्रह्मैति कीर्त्यते तस्मिन्नण्डे स भगवानुषित्वा परिवत्सरम् स्वयमेवात्मनो ध्यानात् तदण्डमकरोद्विदाः ताभ्यां स सकलाभ्यां च दिवं भूमिं च निर्ममे मध्ये व्योमदिशश्चाष्टावपां स्थानं च शाश्वतम् उद्बबर्गात्मनश्चैव मनसदसदात्मकम् मनसश्चाप्यहङ्कारमभिमन्तारमीश्वरम् महान्तमेव चात्मानं सर्वाणि त्रिगुणानि च विषयाणां गृहीतॄणि शनैः पञ्चेन्द्रियाणि च तेषां त्ववयवान् सूक्ष्मान् षण्णामप्यमितौजसां संनिवेश्यात्ममात्रासु सर्वभूतानि निर्ममे यन्मूर्त्यवयवाः सूक्ष्मास्तानि मान्याश्रयन्ति षट् तस्मात् शरीरमित्याहुस्तस्य मूर्तिं मनीषिणा तदा विशन्ति भूतानि महान्ति सककर्मभिः मनश्चावयवैः सूक्ष्मैः सर्वभूतकृतौ व्ययम् तेषामिदं तु सप्तानां पुरुषाणां महौजसां सूक्ष्माप्यो मूर्तिमात्राप्यः सम्भवत्यव्ययात् वयम् आत्यात्यस्य गुणं त्वेषामवाप्नोति परः यो यो यावदिदश्चैषां स च तावद्गुणः स्मृतः सर्वेषां तु स नामानि कर्माणि च पृथक् पृथक् वेदशब्देभ्य एवादौ पृथक् संस्थाश्च निर्ममे कर्मात्मनां च देवानां सोऽसृजत्प्राणिनां प्रभुः सात्यानां च गणं सूक्ष्मं यज्ञं चैव सनातनम् अग्निवायुरभिभ्यस्तु त्रयं ब्रह्म सनातनम् सुदोहयज्ञसिद्ध्यर्थं मृत्युजुः सामलक्ष्मणम्
कालं कालविभक्तिश्च नक्षत्राणि ग्रहांस्तदा सरिदस्सागरान् शैलान् समानि विषमानि च तपोवाचं रतिं चैव कामं च क्रोधमेव च सृष्टिं सजर्ज चैवैमां स्रष्टुमिच्छन्निमा प्रजाः कर्मणां च विवेकार्थं धर्माधर्मौ व्यवेचयत् विवेकाय त्वन्त्वैरयोजयैश्चैमा सुखदुःखादिभिः प्रजाः अन्व्यो मात्रा विनाशिन्यो दशार्धानां तु या स्मृताः ताभिः सार्धमिदं सर्वं सम्भवद्यनुपूर्वशः यं तु कर्मणि यस्मिन् संययुङ्क्तप्रथमं प्रभुः स तदेव स्वयं भेजे सृज्यमानः पुनः पुनः हिंस्राहिंस्रे मृदुक्रूरे धर्माधर्मावृता नृते यद्यस्य सोददात् सर्गे तत्तस्य स्वयमाविशत् यदत्तु लिङ्गान्यत्तव स्वयमेव तु पर्यये स्वानि स्वान्यभिपद्यन्ते तथा कर्माणि देहिनः लोकानां तु विवृत्यर्थं मुखबाहुरूपादतः ब्राह्मणं क्षत्रियं वैश्यं शूद्रं च निरवर्तयत् तिदा कृत्वा आत्मनो देहमर्धेन पुरुषो भवत् अर्थेन नारी तस्यां स विराजमसृजत् प्रभुः तपस्तप्त्वा असृजत्यं तु स स्वयं पुरुषो विराट् तं मां वित्तास्य सर्वस्य स्रष्टारं द्विजसत्तमाः अहं प्रजा शुश्रूक्षुस्तु तपस्तत्त्वा सुदुश्चरं पतीन् प्रजानामसृजं महर्षीणादितो दशः मरीचिमत्यङ्गिरसौ पुलस्त्यं पुलकं क्रतुं प्रचेदसं वसिष्ठं च भृगुं नारदमेव च एते मनुंस्तु सप्तान् यान् सृजन् भूरि तेजसः देवान् देवनिकायंश्च महर्षींश्चामितोजसः यक्षरक्षपिशाचांश्च गन्धर्वाप्सरसो असुरान् नागान् सर्पान् सुवर्णां च पितॄणां च पृथग् गणं विद्युतो सनिमेघांश्च रोहित इन्द्रधनुंषिषः उल्का निर्गातकेतूंश्च ज्योतिंष्युश्चावशानी च किन्नरान् वानरान् मत्स्यान् विविधांश्च विहङ्गमान् पशून् मृगान् मनुष्यांश्च व्यालांश्चोभयतो ददः कृमिकीटपतङ्गांश्च यूकामक्षिकमद्गुणं सर्वं च तं समसगं स्थावरं च पृथग्विधम् एवमेतैरिदं सर्वं मन्नियोगान् महात्मभिः यथा कर्म तपो योगाः सृष्टं स्थावरजङ्गमम् येषां तु यादृशं कर्म भूतानामिह कीर्तितं तत्तथाव अभिदास्यामि कर्मयोगं च जन्मनि पशवश्च मृगाश्चैव व्यालाश्चोभयतो ततः रक्षांसि च पिशाचाश्च मनुष्याश्च जरायुजाः अंडजागा पक्षिणः सर्पा नक्रा मत्स्याश्च कश्चपाः यानि चैवं प्रकाराणि स्थलजान्यौदगानि च स्वेदजं तं समसकं यूगामक्षिकमद्गुणम् ऊष्मणश्चोपजायन्ते यश्चान्यक्तिं चिदीदृशम् उद्विग्नास्तावराः सर्वे बीजकाण्डप्ररोहिणः ओषध्यगा बलपाकान्ता बहुपुष्पफलोपगाः अपुष्पाः फलवन्तो ये ते वनस्पतयः स्मृताः पुष्पिणः फलिनश्चैव वृक्षास्तु वयदस्मृताः कुच्छकुल्मं तु विविधं तदैव दृढजातयः बीजकाण्डरुहान्येव प्रधाना वल्य एव च तमसा बहुरूपेण वेष्टिताः कर्महेतुना
अन्तःसज्ञा भवन्त्येते सुखदुःखसमन्विताः एतदन्तास्तु गतयो ब्रह्मात्यागा समुदाहृदाः घोरे अस्मिन् भूतसंसारे नित्यं सततयायिनी एवं सर्वं स सृष्ट्वैदं मां चाचिन्त्य पराक्रमः आत्मन् यन्तर्ददे भूयः कालं कालेन पीडयन् यदा स देवो जागर्ति तदेवं चेष्टते जगत् यदा स्वपिति शान्तात्मा तदा सर्वं निमीलति तस्मिन् स्वपिति दुस्वन्ते कर्मात्मानः शरीरिणः स्वपति स्वकर्मभ्यो निवर्तन्ते मनश्च क्लानिमृच्छति युगपत्तु प्रलीयन्ते यथा तस्मिन् महात्मनि तदा अयं सर्वभूतात्मा सुखं स्वपिति निर्वृतः समो अयं तु समाश्रित्य चिरं तिष्ठति स इन्द्रियः न च स्वं कुरुते कर्म तदोत्क्रामति मूर्तितः यदा अणुमात्रिको भूत्वा बीजं स्थाणुचरिष्णु च समाविशति संसृष्टस्तदा मूर्तिं विमुञ्चति एवं सज्जाग्रत्स्वप्नाभ्यामिदं सर्वं चराचरं सञ्जीवयति च जस्रं प्रमापयति चाव्ययः इदं शास्त्रं तु कृत्वा असौ मामेव स्वयमादितः विधिवद् ग्राहयामास मरीच्यादीं स्वगं मुनीन् एतत्तोऽयं भृगुशास्त्रं श्रावयिष्यद्यशेषतः एतदिमत्तो अधिजगे सर्वमेषो अखिलं मुनिः ततस्तदा स तेनोक्तो महर्षिमनुना भृगु तानब्रवीदृशीन् सर्वान् प्रीतात्मा श्रूयतामिति स्वायम्भुवस्यास्य मनोषट्वं स्यामणवो अपरे सृष्टवन्तः प्रजा स्वामहात्मानो महौजसा स्वारोचिषश्चोत्तमश्च तामसो रैवतस्तदा चाक्षुषुश्च महातेजा विवस्वत्सुदयेव च स्वायम्भुवात्यागा सप्तैदे मनवो भूरि तेजसः स्वे स्वे अन्तरे सर्वमिदमुत्पात्यापुश्चराचरम् निमेषादश्चाष्टौ च काष्ठात्रिंशत्तुदाकलाः त्रिंशत्कलामुहूर्तस्यादहोरात्रं तु तावतः अहोरात्रे विभजते सूर्यो मानुषदैविके रात्रि स्वप्नाय भूतानां चेष्टायै कर्मणामः पित्र्ये रात्यगनीमास प्रविभागस्तु भक्षयोः कर्मचेष्टा स्वगः कृष्णशुक्लस्वप्नाय सर्वरी दैवे रात्यगनी वर्षं प्रविभागस्तयो पुनः अगस्तत्रोदगयनं रात्रि स्यात् दक्षिणायनम् प्राग्मस्य दुःखभागस्य यत् प्रमाणं समासदः एकैकशो युगानां दुग्रमसस्तन्निबोधते चत्वार्याहुसहस्राणि वर्षाणां तत्कृतं युगं तस्य तावत्सदी सन्त्यांसश्च तथाविधः इतरेषु ससन्त्यांसेषु च त्रिषु एकापायेन वर्तन्ते सहस्राणि शतानि च यदेतद् परिसङ्ख्यातमादावेव चतुर्युगम् एतद्द्वादशसहस्रं देवानां युगमुच्यते दैविकानां युगानां तु सहस्रं परिसङ्ख्यया ब्राह्ममेघमगज्ञेयं तावतीं रात्रिमेव च तद्वै युगसहस्रान्तं ब्राह्मं पुण्यमगर्विदुः रात्रिं च तावतीमेव दे अहोरात्रविदो जनाः तस्य सोऽगर्निशंस्यान्ते प्रसुप्तः प्रतिबुध्यते प्रतिबुद्धश्च सृजति मनः सदात्मकं मनःसृष्टिं विकुरुते चोत्यमानं शुश्रूषया आकाशं जायते तस्मात् तस्य सप्तं गुणं विदुः
आकाशात्तु विकुर्वाणात् सर्वगन्धवगगा शुचिः बलवान् जायते वायुः स वै स्पर्शगुणो मतः वायोरपि विकुर्वाणाद्विरोचिष्णुतमोऽनुदम् ज्योतिरुत्पद्यते भास्वत्तद्रूपगुणमुच्यते ज्योतिषश्च विकुर्वाणादापो रसगुणागा स्फुताः अद्यो गन्धगुणा भूमिरिद्देश सृष्टिरादितः यद्भ्राद्वादशसाहस्रमुदितं दैविकं युगं तदेकसप्ततिगुणं मन्वन्तरमिगोच्यते मन्वन्तराण्यसङ्ख्यानि सर्गसंहार एव च क्रीडन्निवैतत्कुरुते परमेष्टि पुनः पुनः चतुष्पात्सगलो धर्मः सत्यं चैव कृते युगे नाधर्मेणागमः कश्चिन् मनुष्यान् प्रतिवर्तते इतरेष्वागमाद्धर्मपादसस्त्वरोऽपितः चौरिगाण्डुतमायाभिर्धर्मश्चापैति पादशः अरोगा सर्वसिद्धार्थाश्चतुर्वर्षः सदायुषः कृते त्रेधादिषु केशामायुर्ग्रसति पादशः वेदोक्तमायुर्मध्यानामाशिषच्चैव कर्मणां पलन्त्युणु युगं लोके प्रभावश्च शरीरिणाम् अन्ये कृतयुगे धर्मास्त्रेधायां त्वापरे अपरे अन्ये कलियुगे नृणां युगह्राशाणोरूपतः तव परं कृतयुगे त्रेधायां ज्ञानमुच्यते द्वापरे यज्ञमेवाहुर्दानमेकं खलु युगे सर्वस्यास्य तु सर्गस्य गुप्त्यर्थं समहाद्युतिः मुखबाहुरूपज्ञानं पृथक् कर्माण्यकल्पयत् अध्यापनमध्ययनं यजनं याजनं तथा दानं प्रतिग्रहं चैव ब्राह्मणा नाम कल्पयत् प्रजानं रक्षणं दानमिज्ञा अध्ययनमेव च विषयेष्वप्रसक्तिश्च क्षत्रियस्य समासतः पशूनां रक्षणं दानमिज्ञा अध्ययनमेव च वणिक्पतं कुशीदं च वैश्यस्य कृषिमेव च एकमेव तु सूत्रस्य प्रभुकर्म समादिशत् एतेषामेव वर्णानां शुश्रूषामनसूयया ऊर्ध्वं नापेर्मेद्यत्तरः पुरुषपरिकीर्तितः तस्मान् मेत्यतमं त्वस्य मुखमुक्तं स्वयंभुवः उत्तमाङ्गोद्भवाज्यैष्ट्याद् ब्रह्मणश्चैव धारणाद् जैष्ट्याद् सर्वस्यैवास्य सर्गस्य धर्मदो ब्राह्मणप्रभुः तं हि स्वयंभू स्वादास्यात्तपस्तप्त्वा अदिदो असृजत् हव्यकव्याभिभाग्या यः सर्वस्यास्य च गुप्तये यस्यास्येन सदा स्नन्ति हव्यानि त्रिदिवौकशः कव्यानि चैव पितरः किं भूतमधिकं ततः भूतानां प्राणिनः श्रेष्ठाः प्राणिनां बुद्धिजीविनः बुद्धिमत्सु नराः श्रेष्ठा नरेषु ब्राह्मणाः स्मृताः ब्राह्मणेषु च विद्वांसो विद्वत्सु कृतबुद्धयः कृतबुद्धिषु कर्तारः कर्तृषु ब्रह्मवेदिनः उत्पत्तिरेव विप्रस्य मूर्तिर्धर्मस्य शाश्वती स हि धर्मार्थमुत्पन्नो ब्रह्मभूयाय कल्पते ब्राह्मणो जायमानो हि पृथिव्यामधिजायते ईश्वर सर्वभूतानां धर्मकोशस्य गुप्तये सर्वं स्वं ब्राह्मणस्येदं यत्किञ्चित् जगति कथं श्रैष्ठ्येनाभिजनेनेतं सर्वं वै ब्राह्मणोर्गति स्वमेव ब्राह्मणो भुङ्क्ते स्वं वस्ते स्वं तदादि च आण्डुसं स्यात् ब्राह्मणस्युपुञ्जते हि इतरे जनाः तस्य कर्म विवेकार्थं शेषानामनुपूर्वशः स्वायम्भुवो मनुर्धीमानिदं शास्त्रमकल्पयत्
विदुषा ब्राह्मणेनैदमध्येतव्यं प्रयत्नतः शिष्येभ्यश्च प्रवक्तव्यं सम्यक् नान्येन केनचित् इदं शास्त्रमदीयानो ब्राह्मणः संस्थितव्रतः मनोवाग्देहजैर्नित्यं कर्मदोषैर्न लिप्यते पुनादिभन्ति वंस्यांश्च सप्तः सप्तः परावरान् पृथिवीमपि चैवे मां कृष्णामेको अभिशोर्गति इदं स्वस्थेनं श्रेष्ठमिदं बुद्धिविवर्धनम् इदं यशस्यमायुष्यम् इदं निःश्रेयसं परम् अस्मिन् धर्मे अखिले नोक्तौ गुणदोषौ च कर्मणां चतुर्णामपि वर्णानामाचारश्चैव शाश्वतः आचारः परमो धर्मः श्रुत्योक्तः स्मार्त एव च तस्मादस्मिन् सदा युक्तो नित्यं स्यादात्मवान् द्विजः आचाराद्विच्युतो विप्रो न वेदबलभस्नुते आचारेण तु संयुक्तः सम्पूर्णफलभाग् भवेत् एवमाचारदो दृष्ट्वा धर्मस्य मुनयो गतिं सर्वस्य तपसो मूलमाचारं जगृहुः परम् जगतश्च समुद्भक्तिं संस्कारविधिमेव च व्रतचर्योपचारं च स्नानस्य च परं विधिं दारादिगमनं चैव विगाहानां च लक्षणं महायज्ञविधानं च श्राद्धकल्पं च शाश्वतं वृत्तीनां लक्षणं चैव स्नातकस्य व्रतानि च पक्ष्यापक्ष्यं च शौचं च द्रव्याणां शुद्धिमेव च स्त्रीधर्मयोगं तापस्यं मोक्षं संन्यासमेव च राज्ञस्य धर्ममखिलं कार्याणां च विनिर्णयं साक्षिप्रश्नविधानं च धर्मं स्त्रीपुंस्योरभिः विभागधर्मं द्यूतं च गण्डकानं च शोधनं वैश्यशूद्रोपचारं च संकीर्णानां च संभवम् आपद् धर्मं च वर्णानां प्रायश्चित्तविधिं तथा संसारगमनं चैव त्रिविधं कर्म संभवं निःश्रेयसं कर्मणां च गुणदोष परीक्षणं देशधर्मान् जातिधर्मान् कुलधर्मान् च शाश्वतान् पाषण्डगणधर्मां च शास्त्रे अस्मिन्नुक्तवान् मनुः यतैदमुक्तवान् शास्त्रं पुरा पृष्टो मनुर्मया तथैदं यूयमप्यत्य मत्सकाशान्निबोधतः गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः श्रीहरये नमः श्रीहरये நமக. இந்த முதல் நாள் முதல் ஆடியோ இது மேஷ ராசியில் பிறந்தவர்கள், மேஷ லக்னத்தில் பிறந்தவர்கள் இதை அடிக்கடி கேட்டு வருவது நல்லது. மேஷராசி என்று சொல்லும் பொழுது தெரியாதவர்களுக்காக சொல்கின்றோம், தெரிந்தவர்கள் பல பேருக்கு தெரியும். அஸ்வதி பரணி கார்த்திகை 1ஆம் பாதம் மட்டும் மேஷராசியை சேர்ந்தது ஆகும். கார்த்திகை 2, 3, 4 ரிஷபராசிக்கு போய்விடும். ஆகவே அஸ்வதி முழு நட்சத்திரம், பரணி முழு நட்சத்திரம், கார்த்திகை 1ஆம் பாதம் உடையவர்கள் மட்டும் இந்த மேஷராசியில் உடையவர்கள் கேட்க வேண்டும். அதைப்போல் மேஷ லக்னத்தில் பிறந்திருந்தால் அவர்களும் கேட்க வேண்டும். மேஷ லக்னம் என்கின்ற பொழுது நமக்கு அதே அஸ்வதியில் பரணியில் கார்த்திகை 1ஆம் பாதத்தில் லக்ன புள்ளி விழுந்திருந்தால் அவர்கள் இதை கேட்க வேண்டும். ராசியும் லக்னமும் ஒன்றாகவே இருந்தால் ஒரே ஒரு தடவை மட்டும் கேட்டால் போதுமானது. ராசியும் லக்னமும் வெவ்வேறாக வரும்பொழுது லக்னத்துக்கு உண்டானதையும் ராசிக்கு உண்டானதையும்
நாம் கேட்க வேண்டும்.